यत्प्रेषिता वरुणे नताशीभगं समवल्गता तदा आप्नोदिन्द्रो भो गितिस्तस्मादापोऽनुस्तना आप्यायस्व समेतु ते विश्वतः सोमवृष्णियं भवाजस्य सङ्गते आप्यायस्वमदिन्तमसोम विश्वाभिरुतिभिः भवानः सप्रथस्तमः सन्ते पयागिंसि समुयन्तु वाजा संवृष्णियान्यभिमातिशाहः आप्यायमानो मानो अमृताय सोमद्विश्रवागश्चुत्तमानिधिष्वा जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भव भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरे एभ्योऽथ घोरे एभ्यो घोरघोरतरेभ्यः अधिक्राविण्णोऽकारिषन् जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरप्रण आयुगुंशितारिषत् आदधिक्राशवसा पञ्चकृष्टीः सूर्य इव ज्योतिषापस्तता न शुक्रमसि ज्योतिरसिते ज्योषि देवो वः सवितोत्पुनात्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः घृतं मिमिक्षिरे घृतमस्ययो निर्घृते श्रितो घृतमुवस्य धाम अनुष्वधमावह मादयस्व स्वाहा कृतं वृषभवक्षि हव्यम् मधुवातार्तायते मधुक्षरन्ति सिन्धवः माध्वी ईर्णः सन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगुं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागम् अस्तु सूर्यः माद्वीर्गावो भवन्तु नः यन्मधुनो मधव्यं परममन्नाद्यं वीर्यं तेनाहं मधुनो मधव्येन परमेणान्नाद्येन वीर्येण परमो ओन्नादो मधव्योऽसानी तान शिवाः शर्करास्सन्तु सर्वाः अग्नेरेतश्चन्द्रगं हिरण्यम् अभ्यस्सम्भोतममृतं प्रजासु तत्सम्भरन्नुत्तरतो निधाय अतिप्रयच्छन्दुरितिन्तरेयं स्वादुःपवस्वदिव्याय जन्मने स्वादुरिन्द्राय सुहवी एतुनाम्ने याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चद्वगुंहसः मानोवधीः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीर्षः ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः या तैष शिवतमा शिवं बभूव ते धनुः शिवा शरत्या यातवतया नो रुद्रमिणया या ते रुद्रशिवा तनुरघोरापापकाशिनि तया नस्तनु वा शन्तमया गिरिशन्ताभि चाकशीः यामि शृङ्गिरिशन्तहस्तेऽभिष्यस्तवे जगत् शिवे नवचसा त्वा नमस्ते अस्तु विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय नित्यानन्दाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवायशङ्कराय श्रीमन्महादेवाय नमः ॐ श्रीशङ्कराचार्यवर्याय नमः ब्रह्मानन्दप्रदायकाय नमः अज्ञानतिमिरादित्याय नमः सुज्ञानाम्बुधिचन्द्रमसे नमः वर्णाश्रमप्रतिष्ठात्रे नमः शुभोदयाय नमः विशालकीर्तये नमः वागीशाय नमः सर्वलोकहितोत्सुकाय नमः कैलासयात्रासम्प्राप्तचन्द्रमौलिप्रपूजकाय नमः हस्तामलकयोगीन्द्रब्रह्मज्ञानप्रदायकाय नमः सुरेश्वराख्यसच्छिष्यसंन्यासाश्रमदायकाय नमः नृसिंहभक्ताय नमः सद्रत्नगर्भहेरम्बपूजकाय नमः व्याख्यासिंहासनाधीशाय नमः जगत्पूजाय नमः जगद्गुरवे नमः श्रीमच्छङ्करभगवत्पादाचार्यस्वामिने नमो नमः संवत्सरमेवावरुन्धे मौञ्जीभवति ऊर्वैमुञ्जा मुञ्जाः ऊर्जमेवावरुन्धे चित्रा भवति चित्रम् वा एतत् कर्म यदश्वमेधः समृद्ध्यै